नमो भगवते तस्मै यत एतश्चिदात्मकं वा पुरुषादिबीजाय परस्याभिधीमहि यस्मिन्निदं यतश्चेदं येन दं यायिदं स्वयं यो यस्मात् परमाश्चं परस्त्रं प्रपद्ये स्वयं भुवं महो यः स्वात्मनीदं निजमायार्पितं क्वचिद्विभातं क्वच तत्ततिरोहितम् अविद्वाद्रीकसाक्षी उभयं तदीक्षते स आत्ममूलवतु मां परात्परः कालेन पञ्चत्वमितेषु क्रिस्तन्नसो लोकेषु पालेषु च सर्वहितेषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारे अभिविराजते विभो न यस्य देवा ऋषिया पदं विदु जन्तुर्पुनः को हरति गन्तुमिर्तुं यथा नटस्य कृतिभिर्विचेष्टतो दूरन्त्यनुक्रमणं समावतु दिदृक्षवो यस्य पदमासुमङ्गलं विमोक्तसङ्गा मुनियासु साधवः चरन्तलोकव्रतं प्रणम्बने भूतात्मभूता सुहृदया समे गति न विद्यते यस्य च जन्म कर्म वा न नामरूप गुणदोषेव वा तथापि लोकाप्यसम्भवाय यः स्वमायं तान्नुकालमृच्छति तस्मै नमः परसाय ब्रह्मणे अनन्तशक्तये अरूपाय रूपाय नमः आश्चर्यकर्मणे नमः आत्मा प्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपीय सत्त्वेन प्रतिलभ्याय नस्कर्मेण विपश्चिता नमः कवल्यनाथाय निर्वाण सुख संविदेय नमः शान्ताय घोराय मूढ़ाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषात्मा मूलाय मूल प्रकृते नमः सर्वेन्द्रिय गुणदृष्टे सर्वप्रत्यय हेतवे असत्तक्षायोक्ताय सदाभासाय ते नमः नमो नमस्ते अखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमनाय माहर्णवाय नामोपवर्गाय परायणाय गुणारणीच्छन्नचिदुष्मपाय तक्षोभविस्फोरजितमानसाय नस्कर्म्यभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि माद्रे प्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय श्वांसेन सर्वा तनुभेन मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्ता गृहवित्ता जने सुशक्तये दुष्प्रापणाय गुणसङ्गविवर्जिताय मोक्तात्मभिस्वहृदयपरिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमोक्तिकामा भजन्त इष्टं गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहं व्ययं करोति मेधाभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्ना अत्याद्भुतं तश्चरितं सुमङ्गलं गायन्तयानन्दसमुद्रमगना
तमक्षरं ब्रह्म परमं परेशम् अव्यक्तमाध्यात्मयोगगम्यम् अतीन्द्रियं सूक्ष्ममेवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचरः नामरूपविभेदेन फलज्ञः च कल्याकृताः ॐ यथार्चिष्वग्ने सवितुर्गवस्तयो निर्यान्ति संयांसाकृतं स्वरोचिषाः ॐ तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनाखानेन शरीरसर्गा स वै न देवासुर्यमृतङ्गः न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्मणा सन्न चासन् निषेधशेषो जयदादशेषा जीजिर्विषेहनामिहामुया किम् अन्तर्बहिश्चापि वयोन्या इच्छामि कालेन नायस्य विप्लवा तस्यात्मलोकवर्णस्य मोक्षम् ॐ सोऽहं विश्वासृजं विश्वं विश्वं विश्ववीरसं विश्वात्मनजं ब्रह्म प्रणतोऽस्मि परमं पदम् ॐ योगरन्दितकर्माणो ॐ हृदययोगविभावितेय योगनो यम्मा प्रवसन्ति योगे सम्मतं नातोऽस्मयम् ॐ नमो नमस्तोऽभ्यसाय वेगम् शक्तित्रयायाखिलदिगुणाय प्रापन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवापवर्तमने ॐ नायं वेद स्वामात्मनं यच्छहन्द्याहतं महतम् ॐ तं दुरत्यमहतम्यं भगवन्तमीतोऽस्मह्यं श्रीशुक्वाच एवं गजेन्द्रमुपर्णे निर्विशेषं ब्रह्माद्विविधलिङ्गाभिधाभिमानं नयते यदोप ॐ स श्रीपूर्णिखलात्मवातं वा तत्राखिलामरमयो हरिराविरासि तं तद्वदार्थोपलभ्य जगन्निवासः स्तोत्रं निशम्यं द्विजयसः संस्तुवद्दिं छन्दोमयेन गरुडेन संव्यमानं चक्रयुधो गमदासु यतो गजेन्द्र सोऽवन्त सरस्वबलेन गृहीता आर्तो दृष्ट्वा गरुतमति हरिं खमुपातचक्रम् औक्षिप्य साम्बोजकरं गिरिमाः कृच्छं नारायणखिलोग्रो भगवन्नमस्तेय तं वीक्षं पीडितमजं सहसावतीर्य सग्राहमाशुं सरसा कृप्योज्जहार ग्रहादविपाटितमुखाद गजेन्द्र पश्यतां हरिरामुदे ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंसायां सहितायाम् अष्टमस्कन्धे गजेन्द्रमोक्षणे तृतीयोऽध्याय हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत् ओं